ॐ मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे क्षन्तव्यः अजन्तस्त्रीलिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे तत्र सर्वादौ वयं व्रश्च भ्रश्च इति सूत्रे प्रकारान्तरेण या व्याख्या कैश्चित् क्रियते तस्याः व्याख्यायाः विषये पठितवन्तः। तत्र मूले उक्तं यत् केचित्तु व्रश्चादिसूत्रे दादेर्धातोऽर्थः इति सूत्रात् धातोः इति अनुवर्तयन्ते। नाम धातोः इत्यस्य अनुवर्तनं कुर्वन्ति। नाम धातोः एव अन्ते यः छकारः यश्च शकारः तस्य एव तत्र षत्वं भवति। शब्दरूपस्य अथवा प्रातिपदिकरूपस्य तु अन्ते विद्यमानस्य षत्वं न भवति, छकारस्य शकारस्य वा। तन्मते तु जष्ट्वेन जकारः भवति, नाम सप्तमी बहुवचने। अपि च तत्र भ्यामादौ सत्यपि भ्यामादौ परतः अपि। तन्मते जष्ट्वेन जकारे निज्भ्यां निज्भिः इत्येवं रीत्या प्रयोगाः भवन्ति। कथयति चोः कु इति कुत्वन्तु न भवति, कुतः जष्ट्वस्य असिद्धत्वात् इति तत्र अस्माभिः मूले यदुक्तं तत् पठितम्। अतः तेषां मते निज्भ्यां निज्भिः इत्यादीनि रूपाणि भवन्ति। ततः सप्तमी बहुवचने तत्र सुप्रत्यये परतः जष्ट्वं श्चुत्वं च भवति। चर्त्वे च सति निच्छु निच्छु इति रूपद्वयं भवति इति अपि अस्माभिः तत्र मतान्तरेण रूपसिद्धिः अपि अत्र पठिता अन्येषां मतं पुरस्कृत्य। ततः तत्र पद्दन्नोमासि इत्यस्मिन् सूत्रे किञ्चन वार्तिकं यत् पठितं तस्य वार्तिकस्य विषये अपि अस्माभिः तत्र पठितं। तस्य वार्तिकस्य आरम्भः कृतः। तत्र उक्तं मांसपृतनासानूनां मांस्पृत्स्वनो वाच्याः शसादौ वा इति तत्र तद् वार्तिकम् अस्माभिः पठितं। नाम मांस पृतना सानु एतेषां शब्दानां स्थाने मांस इति सकारान्तः आदेशः, पृत् इति तकारान्तः आदेशः, स्नु इति च आदेशः तत्र भवति इति पठितं। तत्र प्रकृते प्रकरणस्य अपेक्षानुसारम् आकारान्तस्त्रीलिङ्गशब्दः एव अस्माभिः अत्र स्वीकृतः पृतना। तस्य स्थाने पृतादेशे सति पृतः पृता पृद्भ्याम् इत्यादीनि रूपाणि साधितानि। पक्षे हलादौ च रमावत् एव रूपाणि तत्र भवन्ति इत्यपि च अस्माभिः तत्र पठितं। ततः परं तत्र गाः पाति इति गोपा इति विश्वपाशब्दवत् गोपा इति शब्दः स्त्रीलिङ्गे अपि भवति। तत्र नास्ति भेदः इति अन्तिमः शब्दः ग्रन्थे आकारान्तस्त्रीलिङ्गस्थः अस्माभिः पठितः। तत्र च अग्रे अस्माभिः इकारान्तशब्दानामपि आरम्भः कृतः। तत्र सर्वादौ इकारान्तेषु मतिशब्दः गृहीतः। तत्र प्रथमविभक्तेः रूपाणि हरिवदेव भवन्ति। अन्यानि रूपाणि अपि प्रायशः हरिवदेव भवन्ति। क्वाचित्कं तत्र परिवर्तनं भवति, क्वचित् विकल्पेन अतिरिक्तं रूपं भवति, क्वचित् शसविभक्ति परतः तत्र तस्मात् छसो नः पुंसि इत्यस्य प्रवृत्तिः न भवति। तत्र नत्वं न भवति, हरीन् इतिवत् मतीन् इति न भवति। तत्र मतीः सस्य ऋत्वे विसर्गे सति पूर्वसवर्ण
दीर्घानन्तरं सस्यऋत्वे विसर्गे सति मतीः इत्यादीनि एव रूपाणि भवन्ति इति च तत्र अस्माभिः पठितम्। ततश्च तत्र विशिष्य चतुर्थी विभक्तेः एकवचने अस्माभिः मतिशब्दस्य तृतीया विभक्तिं यावत् रूपाणि दृष्टानि। मतिः मती मतयः, मतिं मतिः मतिं मती मतीः, मत्या मतिभ्यां मतिभिः। चतुर्थी विभक्तेः एकवचने हरये इतिवत् मतये इत्यपि रूपं भवति, परन्तु तदेकमेव रूपं भवति इति न, रूपान्तरम् अपि नाम अन्यद्रूपमपि तत्र भवति। अतः तत्र तद्विषये नाम तस्य मत्यै इत्यस्यापि रूपस्य लाभः यथा स्यात् तच्च रूपं नदी कार्यं विधाय एव प्राप्तुं शक्यते। तदर्थं तत्र नदीसंज्ञायाः विकल्पार्थम् अस्माभिः ङितिह्रस्वश्च इत्यस्य सूत्रस्य आरम्भः कृतः वर्तते। अस्य सूत्रस्य अस्माभिः पदच्छेदः दृष्टः, अत्र किं किम् अनुवर्तते इति अस्माभिः दृष्टं। प्रकृते अस्मिन् वाक्ये नाम अस्मिन् सूत्रे तत्र वाक्यद्वयेन सूत्रार्थः सम्पद्यते, नाम अस्य सूत्रस्य वाक्यद्वयेन अर्थः सम्पद्यते इत्येवं रीत्या तत्र अस्माभिः पठितम्। अतः तस्य तत्र पठनाय नाम सूत्रस्य अर्थस्य निर्माणाय बहवः उपयोगिनः विषयाः व्याख्यायाम् अस्माकं कृते बोधिताः। गतपाठस्य अन्ते च अस्माभिः ते पठिताः। तत्र पश्यन्तु, इतः ङितिह्रस्वश्च एतदनन्तरं व्याख्यात्रा तत्र उक्तम्, अत्र चकाराद् वाक्यद्वयं तथा हि यूस्त्र्याख्यो नदी इत्यनुवर्तते। ईश्च ऊश्च यू दीर्घाद्यसि च इति पूर्वसवर्णदीर्घनिषेधः भावः छान्दसः स्त्रियम् एवाचक्षते स्त्र्याख्यौ नित्यस्त्रीलिङ्गौ इति यावत्। नेवं स्थानावस्त्री इति सूत्रं नैवर्ज्यम् अनुवर्तते। यङ्वङोः स्थानं स्थितिः ययोः तौ इति विग्रहः। यङ्वङ् प्राप्तियोग्यौ इत्यर्थः। वामि इत्यतः वा इत्यनुवर्तते इति एतावान् व्याख्यायाः भागः गतपाठे अस्माभिः तत्र स्पृष्टः। ततः अधुना अस्माभिः इतः अग्रे पठनीयम् अस्ति। एतावान् भागः प्रकरणस्य अस्य अस्माभिः गते पाठे पठितः। गतः पाठः अजन्तस्त्रीलिङ्गप्रकरणस्य 8मः पाठः प्रवृत्तः। अधुना तावत् अजन्तस्त्रीलिङ्गप्रकरणस्य अस्य 9मः पाठः तत्र आरब्धः भवति। तत्र अग्रे अनुसरामः। नाम सूत्रार्थः यः अत्र कर्तव्यः तस्य प्रथमं वाक्यं कथं सम्पन्नं भवति इति कथ्यमानं वर्तते। कथयति, ततश्च इयङ्वङ् स्थानौ स्त्रीशब्दभिन्नौ, नाम स्त्रीशब्दम् अतिरिच्य ये अन्ये शब्दाः सन्ति, इयङ्वङ् स्थानौ कौ तौ नित्यस्त्रीलिङ्गौ ईदूतौ, नाम तादृशः ईकारान्तः नाम दीर्घ ईकारान्तः शब्दः, तादृशश्च दीर्घोकारान्त अर्थात् दीर्घ ऊकारान्तः शब्दः। एवं खलु। अपि च सः कीदृशः भवेत्? इयङ्वङ् स्थानी भवेत्, नाम तौ द्वौ इयङ्वङ् स्थानौ भवेताम्, नाम तयोः स्थाने इयङादेशः ऊङादेशः यः भवति तस्य आदेशस्य कर्तव्यस्य योग्यता स्यात् तयोः द्वयोः शब्दयोः। तच्च अनुपदमेव अग्रे अग्रे उदाहरणेषु स्फुटीभविष्यति। समीचीनं। नदीसंज्ञं वास्तः ङिति परे इति वाक्यमेकं सम्पद्यते। नाम सूत्रस्य अर्थे एकं वाक्यं नाम एकप्रकारकः अयं सूत्रार्थः तत्र सम्पन्नः भवति। समीचीनं।
कथयति अग्रे। पुनरपि यू इत्यनुवर्तते। समीचीनं। नाम अत्र यू इत्यस्य पुनः अनुवर्तनं भवति। ईश्च ऊश्च यू कथयति ह्रस्वः इति तत्र प्रत्येकम् अन्वेति। नाम व्याख्यानादेव अत्र यू इत्यस्य आवर्तनं क्रियते, पुनः अत्र यू स्वीक्रियते। तत्र ह्रस्वः इति तत्र प्रत्येकम् अन्वेति। नाम यू इत्यस्य ह्रस्व इकारान्ततया अपि विग्रहः भवितुम् अर्हति। नाम इश्च उश्च यू भवितुम् अर्हति, ईश्च ऊश्च इत्यपि यू इति भवितुम् अर्हति। समीचीनं। तर्हि तत्र कथयति ह्रस्वः इति तत्र प्रत्येकम् अन्वेति। नाम इश्च उश्च इति तस्य विग्रहं यदा कुर्मः तदा प्रत्येकं ह्रस्वः इति सम्बध्यते। नाम तत्र प्रत्येकं नाम इकारोऽपि उकारोऽपि उभाभ्यां तत्र तस्य सम्बन्धः वर्तते ह्रस्व इत्यस्य। समीचीनं। सूत्रयः इति ह्रस्वश्च इत्यत्र ह्रस्वः पठितः वर्तते। प्रथमं वाक्यं यत् सम्पन्नं तत्तु च ग्रहणसामर्थ्यात् पूर्वं याः अनुवृत्तयः अत्र आगताः तासाम् अनुवृत्तीनां स्वीकारेण प्रथमं वाक्यं सम्पन्नम्। अर्थात् दीर्घः यः ईकारः तदन्तस्य, दीर्घश्च यः ऊकारः तदन्तस्य चापि, परन्तु इयं स्थानीभूतस्य, नाम दीर्घः यः ईकारः तदन्तस्य इयं स्थानीभूतस्य, दीर्घः यः ऊकारः तदन्तस्य उवं स्थानीभूतस्य तत्र विकल्पेन नदीसंज्ञा भवति। समीचीनम्। अपि च ह्रस्वः यः इकारः तदन्तः यः शब्दः अर्थात् ह्रस्व इकारान्तः, ह्रस्वः यः उकारः तदन्तः यः शब्दः अर्थात् ह्रस्व उकारान्तः यः शब्दः स्त्र्याख्यः तद् अग्रे उच्यते। नाम स्त्र्याख्यौ इत्यनुवर्तते। नाम स्त्रीलिङ्गे विद्यमानः। कथयति स्त्रीलिङ्गौ इति एतावदेव विवक्षितं। नाम सः इकारः अथवा उकारः अथवा सः इकारान्तः उकारान्तः च यः शब्दः अथवा इकारान्तोकारान्तौ यौ शब्दौ स्तः, नाम इकारान्तेन सर्वेपि गृहीताः, उकारान्तेन च सर्वेपि गृहीताः। सः नित्यस्त्रीलिङ्गे स्यात् इति अपेक्षा वर्तते। दीर्घ इकारान्तः दीर्घ ऊकारान्तः अपि दीर्घ ह्रस्व इकारान्तः ह्रस्व उकारान्तः अपि नित्यस्त्रीलिङ्गे अपेक्षितः अस्ति। कथयति तत्र किम् उक्तं नित्यस्त्रीलिङ्गौ इति नैव स्त्रीलिङ्गौ इत्यतावदेव विवक्षितं, न तु नित्यस्त्रीलिङ्गौ इति। ओहो तथा कथयन् अस्ति। एवं तत्र सत्यं पुनः वदामि। दीर्घ ईकारान्तः दीर्घ ऊकारान्तः च यः इयं स्थानीभूतः उवं स्थानीभूतश्च, इयं स्थानी उवं स्थानी च सः नित्यस्त्रीलिङ्गे अपेक्षितः। परन्तु ह्रस्व इकारान्तः ह्रस्व उकारान्तः च यः वर्तते सः नित्यस्त्रीलिङ्गे भवतु इति नास्ति। तदेव उक्तं। तत्र स्त्रीलिङ्गौ इत्येतावदेव विवक्षितं। तत्र स्त्रीलिङ्गे अस्ति चेत् पर्याप्तं, न तु नित्यस्त्रीलिङ्गौ। नाम नित्यस्त्रीलिङ्गता एव तस्य अपेक्षिता इति नास्ति। तत् किमर्थं तत्र भेदः कृतः तद् अग्रे स्पष्टीभविष्यति। कुतः? व्याख्यानात्, नाम व्याख्यानबलात्। कथयति वामी इत्यतः वेत्यनुवर्तते। अत्रापि नाम द्वितीयवाक्यकरणसमयेपि वामी इत्यतः वा इत्यस्य अनुवर्तनं भवति। ततश्च नाम वाक्यान्तरं किं सिद्धं भवति तद् कथयति। ततश्च स्त्रीलिङ्गौ ह्रस्वौ च इवर्णो वर्णौ नदीसंज्ञौ वा स्तः। ह्रस्व इकारान्ताः ह्रस्व उकारान्ताः च ये शब्दाः वर्तन्ते स्त्रीलिङ्गे तेषां नदीसंज्ञा ङिति परतः, नाम ङितप्रत्ययः यदा परतः भवति, ङितप्रत्ययाश्च चत्वारः सुप्सु, ङिति परतः विकल्पेन नदीसंज्ञौ स्तः इति वाक्यान्तरं सम्पद्यते इति भिन्नं वाक्यम् एकम् अत्र सम्पन्नं भवति इति। एवं रीत्या पृथक् पृथक् वाक्यद्वयं सरलतया सारल्येन अस्माकं कृते बोधयित्वा इदानीं भवन्तः सूत्रार्थं मूले यदि पठिष्यन्ति
तर्हि भवतां सरलतया अवगमनं भविष्यति इति एतावत् बोधयित्वा तदनन्तरम् अस्मान् मूले विद्यमानं सूत्रार्थं बोधयन् अस्ति। तत्र व्याख्याता तत्र इङ्गितं करोति। किं कथयति? तदाह इं स्थानम् इत्यादिना मूले पश्यन्तु। इं स्थानं स्त्रीशब्दभिन्नौ अस्त्री इत्यपि तत्र अनुवर्तते इत्यतः स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ ईदूतौ, एवं खलु? नाम नित्यस्त्रीलिङ्गे विद्यमानः ईकारान्तः ऊकारान्तः च ये शब्दाः वर्तन्ते ते सम्यक् एतावता एकं वाक्यं सम्पन्नम्। अग्रे ह्रस्वौ च इवर्णो वर्णौ, नाम ह्रस्व इकारान्तः ह्रस्व उकारान्ताः च ये वर्तन्ते ते स्त्रियां, ते तु स्त्रियाम् इत्येव उक्तं, नित्यस्त्रियाम् इति न उक्तं। स्त्रियां वा नदिसंज्ञौ स्तः विकल्पेन नदिसंज्ञौ भवतः ङिति परे, नाम ङित् प्रत्ययः यदा परतः भवति तदा इत्युक्तं। समीचीनं। तर्हि व्याख्यायाम् आदौ वाक्यद्वयं यत् पठितं तस्य वाक्यद्वयस्य श्रवणेन इदानीं मूले यः सूत्रार्थः उक्तः तस्य अर्थः बुद्धौ प्रविष्टः स्यात् इति अहं चिन्तयामि। अस्तु, अग्रे कथयति। किं कथयति पश्यन्तु। द्वितीयवाक्ये अपि स्त्रीलिङ्गे नित्यविशेषणत्वे तु, एवं खलु? नाम स्त्रीलिङ्गे यदि नित्यतया नाम नित्यस्त्रीलिङ्गे विद्यमानः शब्दः एव यः वर्तते तस्य एव तत्र विकल्पेन नदीसंज्ञा भवति इति यदि कुर्मः ह्रस्व इकारान्तानां ह्रस्व उकारान्तानां पक्षे, तदा तु कथयति इषु अशनि अरणि प्रभृतीनाम् उभयलिङ्गानाम् एते तादृशाः शब्दाः वर्तन्ते ये स्त्रीलिङ्गे अपि भवन्ति पुल्लिङ्गे अपि भवन्ति। यथा इषु इति शब्दः स्त्रीलिङ्गे अपि वर्तते पुल्लिङ्गे अपि वर्तते। एवमेव अशनि इति शब्दः स्त्रीलिङ्गे अपि वर्तते पुल्लिङ्गे अपि वर्तते। अरणि इति शब्दः स्त्रीलिङ्गे अपि वर्तते पुल्लिङ्गे अपि वर्तते। प्रभृतीनां नाम इत्यादीनाम् उभयलिङ्गानां कथयति पटुमृदुप्रभृतीनां त्रिलिङ्गानां च। पटुमृदु इत्यादयः प्रायः तत्र विशेषणत्वेन प्रयुज्यन्ते शब्दाः विशेष्यनिघ्नाः ये भवन्ति त्रिषु लिङ्गेषु अपि ये प्रयुज्यन्ते। एषः पटुः एषः पट्वी एतत् पटु त्रिलिङ्गानां च ङिति नदीविकल्पो न स्यात्। नाम ङिति प्रत्यये परतः नदी संज्ञायाः विकल्पः न स्यात्। तर्हि विकल्पं समाश्रित्य अपेक्षितानि यानि रूपाणि भवन्ति तानि न लभ्येरन्। समीचीनम्। अतः व्याख्यानादेव तत्र व्याख्यानं च लक्ष्यं दृष्ट्वा भवति। व्याख्यानादेव नित्यस्त्रीलिङ्गत्वविषयः तत्र ईदूतोः विषये एव आश्रितः अत्र, न तु इदुतोः विषये आश्रितः। नाम दीर्घस्य ईकारान्तस्य शब्दस्य दीर्घस्य ऊकारान्तस्य च शब्दस्य एव तत्र अयं एषा नित्यस्त्रीलिङ्गता आश्रिता वर्तते। ह्रस्वः यः इकारान्तः ह्रस्वश्च यः उकारान्तः तद्विषये तु इदं नाश्रितं वर्तते इति भावः। समीचीनम्। ततः एवम् अग्रे किं कथयति पश्यामः। तत्र ह्रस्वयोः अप्राप्ते दीर्घ नाम किमर्थमिदं सूत्रम् उक्तं? किम् अयं विकल्पः कुतः उच्यमानः वर्तते? किं दीर्घ ईकारान्तानां दीर्घ ऊकारान्तानां च पूर्वं नदी संज्ञानम् उक्ता वा? कथयति ह्रस्वयोः अप्राप्ते नाम ह्रस्व इकारान्ताः ह्रस्व उकारान्ताः ये सन्ति तेषां तु एतावता नदीसंज्ञा नैव उक्ता। तेषां तु अप्राप्ते एषः विकल्पः आरब्धः। दीर्घयोस्तु नेयं स्थानावस्ति इति निषेधाद् अप्राप्ते। नाम दीर्घ ईकारान्ताः दीर्घ ऊकारान्ताश्च ये वर्तन्ते
इयं स्थानिनः शब्दाः तेषां तु नेयं स्थान नेयं स्थान वस्त्री इति एकं सूत्रमग्रे पठिष्यते। तेन नदीसंज्ञायाः निषेधः उच्यते। एवं खलु कथयति इति निषेधः अप्राप्ते अप्राप्ते नदीत्वे विभाषेयं, नाम सर्वथापि अप्राप्तविभाषा एव एषा वर्तते। प्राप्ताप्राप्तविभाषा इति वक्तुं न शक्यते। यदा इयं वं स्थानिनोः ईदूतोः तु तत्र नदीसंज्ञायाः नेयं स्थानावस्त्री इत्यनेन निषेधः उच्यते। स च निषेधः अग्रे अचिरेण पठिष्यते। किञ्च इदुतोः नाम ह्रस्व इकारान्तानां ह्रस्व उकारान्तानां तु एतावता नदीसंज्ञैव नोक्ता आसीत्। तेषाम् अपि नदीसंज्ञा अप्राप्ता आसीत्। अतः उभयथापि अप्राप्तौ सत्यां प्रकृते नदीसंज्ञायाः अयं विकल्पः उक्तः वर्तते। अर्थात् अप्राप्तविभाषा एषा भवति ङिति ह्रस्वश्च इति। समीचीनं। ततः कथयति नदीत्वपक्षे आह आणद्याः इति। मूले पश्यन्तु, सूत्रार्थः ज्ञातः। वयं च कीदृशान् शब्दान् पठन्तः स्मः? ह्रस्व इकारान्तान्। वस्तुतः मया ह्रस्व इकारान्त एवं रीत्या दीर्घ इकारान्त एतादृशाः प्रयोगाः ये क्रियमाणाः वर्तन्ते तेषां साधुत्वं नास्ति। परन्तु स्पष्टप्रतिपत्त्यर्थं मया सन्धेः अभावं कृत्वा उच्यमानं वर्तते। ह्रस्वेकारान्तानाम् इति वा वक्तव्यं मया, ह्रस्वोकारान्तानाम् इति वा मया वक्तव्यम्। अस्तु, स्पष्टतार्थं क्वचित् तथा आश्रयितुं शक्यते, दोषो नास्ति। भवतु नाम, यद्यपि अपदन्न प्रयुञ्जीत इत्येव वर्तते। भवतु। ततः किम् उक्तवान्? नदीत्वपक्षे आह आणुनद्याः इति। तत्र आणुनद्याः इति पूर्वम् अस्माभिः पठितमेव अस्ति सूत्रं। बहुशेयस्यै इत्यादिरूपाणां साधनवेलायां कथयति मति ए इति स्थिते। यतः चतुर्थीविभक्तेः प्रसङ्गः अस्ति खलु। मति ए इति स्थिते आटि नाम इदानीं मति इत्यस्य विकल्पेन नदीसंज्ञा जाता वर्तते। नदीसंज्ञा यस्मिन् पक्षे वर्तते तस्मिन् पक्षे इदमुच्यमानं वर्तते। मति इत्यस्मात् परतः ङित् यः वर्तते ए, तस्य आणुनद्याः इत्यनेन आडागमः भवति। मति आ ए। तदनन्तरं वृद्धौ अर्थात् आटश्च इति वृद्धिविधायकं सूत्रम् अस्माभिः पूर्वं पठितं। वृद्धौ अर्थात् आ ए अनयोः वृद्धिः भवति ऐ। कथयति वृद्धौ यणि। तर्हि मति ऐ समीचीनं। ततः यण भवति मत्यै इति सिद्धं रूपमाह मत्यै इति। सम्यक्। पक्षे मतये नाम यत्र नदीसंज्ञा न भवति तत्र तु घिसंज्ञा सावकाशः वर्तते। तत्र तु घिसंज्ञायाः अवकाशः अस्ति एव। कथयति तदेव अग्रे। नदीत्वाभावपक्षे शेषो घ्यसखि इति घित्वात् नाम घिसंज्ञा भवत्येव। घेर्ङिति इति गुणे तेन गुणः भवति इकारस्य स्थाने एकारः आगच्छति। ततः मते ए कथयति अयादेशे एचोयवायावः इत्यनेन अयादेशः क्रियते। मतय ए मतये इति रूपं सिद्धं भवति। कथयति हरिशब्दवत् रूपं नाम हरिशब्दस्य यथा हरये इति रूपं साधितं तद्वत् प्रकृते अपि मतये इति रूपं साधयितुं शक्यते इति भावः। समीचीनं। तर्हि चतुर्थीविभक्तेः एकवचने रूपद्वयम् अस्माभिः इकारान्तस्त्रीलिङ्गशब्दानां पठितं। ततश्च अत्र द्विवचने हरिभ्याम् इति वदेव मतिभ्याम् इति रूपं भवति। बहुवचने च हरिभ्यः इति वदेव भ्यसि सति मतिभ्यः इति च रूपं तत्र भवति। समीचीनं। ततः अग्रे कथयति ङसि ङसोः आटि नदीत्वपक्षे कथयन् अस्ति। नाम ङसि इत्यपि ङित् प्रत्ययः वर्तते, ङस् इत्यपि ङित् प्रत्ययः वर्तते। अतः कथयति नदीत्वपक्षे ङसि ङसोः आटि नाम ङसि प्रत्ययः परतः ङस् प्रत्यये च परतः आटि वृद्धिः आकारः मति
आ अस् वृद्धिः भवति आकारः। मति आस् ततः यण् भवति। मत्य आस् मत्यास् तदेव कथयनस्ति यण् मत्याः इति रूपं भवति। समीचीनम्। अग्रे कथयति नदीत्वाभावे मतेः नाम यथा हरेः इति रूपं साधितं तत्र पूर्वपरयोः पूर्वरूपं भवति स्म ङसिङ्गसोश्च इत्यनेन हरि अस् तत्र इकार तत्र आदौ गुणः भवति स्म हरे अस् तदनन्तरं ङसिङ्गसोश्च इत्यनेन पूर्वरूपं भवति स्म ए अ इत्यनयोः द्वयोः स्थाने ए इत्येव भवति स्म तद्वत् अत्रापि। अतः मतेस् सस्य ऋत्वविसर्गे सति मतेः इति रूपं भवति। तर्हि नदीत्वपक्षे मत्याः नदीत्वाभावपक्षे मतेः इति रूपद्वयम् अत्र भवति। द्विवचने पञ्चमे द्विवचने तत्र मतिभ्याम् इति रूपं पञ्चमे बहुवचने च मतिभ्यः इति च रूपं तत्र भवति। समीचीनं। ततः तत्र षष्ठी विभक्तिः भवति। षष्ठी विभक्तेः एकवचने यथा पञ्चमी विभक्तेः एकवचने रूपद्वयं साधितं तद्वदेव तत्रापि रूपद्वयं भवति। तत्र मतेः अपि च तदेव मत्याः इति नदीत्वपक्षे आडागमः भवति तदभावपक्षे मतेः इति रूपं भवति। समीचीनम्। द्विवचने ओस् इति प्रत्ययः भवति सामान्यतया यण् भवति मत्योस् सस्य ऋत्वविसर्गे सति मत्योः इति रूपं सिद्धं भवति हर्योः इतिवत्। षष्ठी द्विवचने कथयति आमि व्याख्यातारं पश्यन्तु आमि अपि च इतः प्राक्तनेषु रूपेषु कानिचन रूपाणि मूले अपि दत्तानि सन्ति तानि अपि भवन्तः दृष्टवन्तः स्युः एव। तत्र मत्यै मतये मत्याः मतेः इत्येवं रीत्या रूपद्वयं प्रदत्तं। षष्ठीविभक्तेः बहुवचने व्याख्याता कथयन् अस्ति विशेषं कथयति आमि नदीत्वाभावे अपि नाम नदीत्वं तत्र नास्ति तथा अपि ह्रस्वान्तत्वान् नुटि ह्रस्वनद्यापो नुट् नदीसंज्ञा नास्ति चेत् चिन्ता नास्ति आवन्तोपि एषः शब्दः नास्ति चिन्ता नास्ति तथापि अत्र नुट् भवति। कुतः यतोहि मति इति यः शब्दः वर्तते सः ह्रस्वान्तः वर्तते अतः ह्रस्वनद्यापो नुट् इत्यनेन सूत्रेण तत्र आमः नुडागमः सम्भवति। समीचीनं। तर्हि मति न आम् मति नाम् कथयति नुटि दीर्घः नाम नामि इत्यनेन दीर्घः भवति अतः मतीनाम् इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः कथयति ङौ विशेषमाः सप्तमीविभक्तेः एकवचनं वर्तते तत्र कश्चन विशेषः वर्तते अतः तं विशेषमाः नदीत्वपक्षे इति मूले पश्यन्तु। नदीत्वपक्षे औत् इति ङेः औत्वे प्राप्ते औत् इत्यनेन सूत्रेण ङेः स्थाने औत्वं प्राप्तं तथा चेत् मतौ इति तत्र मति औ ततः यणि सति मत्यौ सख्यौ इतिवत् मत्यौ इति अनिष्टं रूपं स्यात् परन्तु तत्तु नापेक्षितम् अत्र रूपद्वयमपेक्षितं वर्तते मत्यां मतौ इति च। तर्हि कः सः उपायः आश्रयणीयः येन द्विविधान्यपि रूपाणि अत्र सिद्धानि भवन्तु। समीचीनं। तर्हि तत्र कथयति ङौ विशेषमाः कथयति नदीत्वपक्षे इति तर्हि कथयति मूले पश्यन्तु मूले उक्तमेव नदीत्वपक्षे औत् ङेः औत्वे प्राप्ते तत्र व्याख्याता कथयन्नस्ति नदीत्वपक्षे घित्वा भावात् नाम यस्मिन् पक्षे नदीसंज्ञा वर्तते तस्मिन् पक्षे घिसंज्ञा तु न सम्भवति यस्मिन् पक्षे नदीसंज्ञा नास्ति तस्मिन् पक्षे तु नदीसंज्ञा भवत्येव। सम्यक्। घित्वा भावात् अच्च घेः इति अत्वसन्नियोगशिष्टम् औत्वं न भवति। समीचीनं। नाम अच्चघेः नाम तत्र घिसंज्ञा एव नास्ति तर्हि अच्चघेः इत्यनेन औत्वं न सम्भवति अत्वमपि न सम्भवति औत्वमपि न सम्भवति तत्तु घिसंज्ञा तदर्थमपेक्षिता वर्तते। वयं तु तस्य पक्षस्य चर्चां कुर्वन्तः स्मः यस्मिन् पक्षे घिसंज्ञैव नास्ति।
समीचीनम्। अग्रे कथयति किन्तु ङेरामिति प्राप्तं, नाम ङेरां नद्यां निभ्यः इत्यनेन सूत्रेण अत्र नदीसंज्ञकात् परतः विद्यमानस्य ङि इत्यस्य स्थाने आमादेशः प्राप्तः। तदपि अत्र नापेक्षितः। कथयति तद् बाधित्वा, नाम तस्य अपि बाधं कृत्वा औत् इति केवलम् औत्वे परत्वात् प्राप्ते सति इत्यर्थः। नाम ङेराम् इत्यस्यापि औत् इत्यनेन केवलम् औत्वे परत्वात् प्राप्ते सति, नाम परत्वात् अत्र औत् इत्यनेन केवलम् औत्वमेव प्राप्नोति। केवलम् औत्वं तु अत्र नापेक्षितं खलु। समीचीनं। केवलम् औत्वमेव तु अत्र नापेक्षितम्, पक्षे अपेक्षितं। परं मत्याम् इति प्रयोगसाधनवेलायां तु सत्यं ङेः आमेव अपेक्षितः एवं खलु। परन्तु ङेरां नद्यां निभ्यः इत्यस्य अपवादः औत् अस्ति, तस्य अत्र प्राप्तिः अस्ति। परन्तु अत्र औदेव अपेक्षितः, आमः बाधः भवतु, ङेः आमादेशस्य बाधः भवतु इत्यपि नापेक्षितं। तर्हि किं कर्तव्यं? तर्हि किञ्चन वचनं तादृशम् आरब्धव्यं येन ङेरां नद्यां निभ्यः इत्यस्य अपवादः यः औत् तस्यापि बाधः भवतु। समीचीनं। तदर्थम् अत्र सूत्रम् आरभ्यते। अत्रत्य अष्टाध्यायी अपि भवतां पुरतः स्यात्। कथं एतेषु द्वित्रेषु सूत्रेषु मिथः बाध्यबाधकभावः अस्ति इति अष्टाध्याय्याः क्रमं पुरस्कृत्य चिन्तयन्तु। पठितः च यः विषयः तं विषयं पुरस्कृत्य अत्र चिन्तनं क्रियते यदि, तर्हि नितान्तमेव विषयः स्पष्टतां याति। समीचीनं। कथयति इदुद्भ्यां सूत्रमस्ति, इदुद्भ्याम् इत्यस्ति। समीचीनं। सूत्रे तत्र एकमेव पदं भवति। किं तद्? इदुद्भ्याम् इत्येव। सप्तमाध्यायस्य तृतीयपादस्य 17-शततमं सूत्रमिदं भवति। समीचीनम्। इत् च उत् च अथवा इच्च उच्च इदुतौ ताभ्याम् इदुद्भ्याम्। समीचीनं। तत्र कथयति ङेरामिति सूत्रात् नदीग्रहणं ङेराम् इति च अनुवर्तते। नाम ङेरां नद्यां निभ्यः इत्यस्मात् सूत्रात् नदी इति अनुवर्तते, ङेरां ङेः आम् इति च अनुवर्तते, अन्यन्नानुवर्तते अनपेक्षितत्वात् व्याख्यानात् च। कथयति तदाह नदीसंज्ञकाभ्याम् इत्यादिना सूत्रार्थं पश्यन्तु। मूले उक्तं नदीसंज्ञकाभ्याम् इदुद्भ्यां परस्य, इकारान्तः उकारान्तः च यः शब्दः वर्तते, यस्य नदीसंज्ञा वर्तते, यस्मिन् पक्षे नदीसंज्ञा वर्तते, नदीसंज्ञा यस्मिन् पक्षे प्राप्ता भवति, तं पक्षमादाय इदुद्भ्यां परस्य ङेः आम् स्यात्। ङि प्रत्ययः यः वर्तते तस्य स्थाने आम् इति आदेशः भवति। एवञ्च औत् इति सूत्रस्य नदीसंज्ञापक्षे बाधः कृतः भवति। सम्यक्। ङेरां नद्यां निभ्यः इत्यनेनापि इदं सम्भवति स्म, परन्तु ङेरां नद्यां निभ्यः इत्यस्य अपवादः औत्, सः अत्र नापेक्षितः। अर्थात् आमः बाधः सर्वात्मना अत्र नापेक्षितः। अतः अत्र औत् इत्यस्यापि बाधार्थम् इदं सूत्रम् इदुद्भ्याम् इति भावः। समीचीनं। ततः तत्र कथयति सूत्रार्थः अस्माभिः ज्ञातः। पक्षे इति पक्षे अच्चघेः इति मूले उक्तं खलु। नाम नदीत्वा भावपक्षे अच्चघेः इति अत्वसन्नियोगशिष्टम् औत्वम् इत्यर्थः। तर्हि नदीत्वपक्षे इदुद्भ्याम् इत्यनेन सूत्रेण तत्र आम् इत्यस्य ङे इत्यस्य ङि इत्यस्य आम् इति आगमः भवति। तस्य आमः आणनद्याः इत्यनेन आडागमः भवति। तदनन्तरं वृद्धिः भवति। आडागमः तत्र एतदर्थं यद् ह्रस्वनद्यापनोट् इत्यनेन उडागमः न स्यात्। समीचीनम्। आडागमः भवति। सति आटितु तत्र आटानुट् बाध्यते इति अस्माभिः पूर्वं पठितमेव। अतः सति आटितु मति आम् इत्यवस्थायां मति इत्यत्र विद्यते यः इकारः तस्य यण् भवति, मत्याम् इति रूपं सिद्धं भवति। समीचीनम्।
पक्षे पक्षे तत्र उक्तमेव अच्चघेः हरौ इत्यत्र अस्माभिः पठितमेव खलु। नाम पक्षे अस्य नदीसंज्ञा न भवति, घिसंज्ञा भवति, घिसंज्ञा यदि भवति तस्मिन् पक्षे तु अत्र अच्चघेः इति सूत्रं प्रवृत्तिम् अर्हत्येव। अतः अच्चघेः इत्यस्य सूत्रस्य प्रवृत्त्या तत्र ङि इत्यस्य स्थाने औ इति आदेशः भवति। मति इत्यत्र च इकारः यः अस्ति तस्य स्थाने अ इति आदेशः भवति। मत औ इत्यवस्थायां वृथ्रेचि इत्यनेन वृद्धौ सत्यां मतौ इति रूपं सिद्धं भवति। तदेव व्याख्याता अग्रे कथयन् अस्ति, नदीत्वे तदभावे च रूपम् इति। समीचीनं। कथयति, मत्याम् इत्यत्र सन्निपातपरिभाषायाः अनित्यत्वाद्यण् इति। मति आम् इति खलु। तर्हि तत्र मति इत्यत्र विद्यमानः यः इकारः वर्तते, नाम तस्य इकारान्तत्वधर्मम् आदाय एव तत्र ङेः आम् इति सम्पन्नः खलु। तस्य च आडागमः विहितः, आड् तस्यैव अवयवभूतः। तर्हि आट् सहितः सः आम् मति इत्यत्र विद्यमानस्य इकारस्य विघाताय निमित्तं न भवति। कुतः? सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति। एवं खलु, विघाताय न भवति। कुतः न भवति इति चेत् सन्निपातपरिभाषा अनित्या। सन्निपातपरिभाषायाश्च अनित्यत्वम् अस्माभिः अनुपदमेव पूर्वं विविधैः प्रमाणैः प्रतिपादितम्। समीचीनम्। अग्रे व्याख्याता किं कथयति, एवं श्रुत्यादय इति मूले पश्यन्तु। एवं श्रुत्यादयः इत्युक्तं। व्याख्याता कथयति, आदिना स्मृत्यादिसङ्ग्रहः, नाम श्रुति स्मृति बुद्धि इत्यादयः अन्ये सर्वेपि इकारान्तस्त्रीलिङ्गशब्दाः एवमेव सेत्स्यन्ति यथा मतिशब्दः तत्र अस्माभिः साधितः इति भावः। समीचीनं। ततः तत्र अग्रे विशिष्टः कश्चन विचारः उच्यते। स्त्रीलिङ्गशब्देषु संख्यावाचकः शब्दः कश्चन इकारान्तेषु त्रि इत्यपि भवति। तस्य त्रि इति शब्दस्य विषये कश्चन विशेषाः, केचन विशेषाः अत्र पठ्यमानाः सन्ति। ते विशेषाः अपि अस्माभिः अत्र ज्ञेयाः वर्तन्ते। समीचीनम्। अतः तत्र सूत्रम् अग्रे आदौ आरभ्यते। त्रिशब्दः वर्तते, नित्यबहुवचनान्तः भवति इत्यपि वयं जानीमः। स्त्रीलिङ्गे तस्य रूपाणि कथं भवन्ति, रूपाणि अपि वयं जानीयामः, परन्तु तानि रूपाणि कथं सिद्ध्यन्ति इति अधुना ज्ञातव्यं वर्तते। तत्र सूत्रमारभ्यते, त्रिचतुरोः स्त्रियां तिसृचतसृ इति। समीचीनं। तत्र पदपरिचयः आदौ प्राप्तव्यः। तत्र त्रिचतुरोः इति षष्ठीविभक्तेः द्विवचनान्तं रूपं भवति। स्त्रियाम् इति सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचने भवति। तिसृचतसृ इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। आहत्य अस्मिन् सूत्रे त्रीणि पदानि भवन्ति। समीचीनं। तत्र प्रकृतसूत्रं प्रति किं किम् अनुवर्तते तदपि द्रष्टव्यं, वक्ष्यते व्याख्यात्रा अग्रे। व्याख्यातारं पश्यामः किं कथयति। विग्रहः अपि द्रष्टव्यः खलु। त्रिश्च चतुश्च, त्रिचतुरौ तयोः त्रिचतुरोः इतरेतरयोः द्वन्द्वः भवति। तिसृच चतुसृच, तिसृचतसृ समाहारद्वन्द्वः भवति। अतः नपुंसकलिङ्गे प्रथमाविभक्तेः एकवचने इदं रूपं भवति।
अस्तु, अधुना व्याख्यां प्रति आगच्छामः। किं कथयति? त्रिचतुरोः तिसृ चतुस्र इत्येतौ इत्यर्थः। नाम त्रिचतुरोः स्थाने तिसृ इति, नाम त्रि इत्यस्य स्थाने तिसृ इति आदेशः, चतुर् इत्यस्य स्थाने च चतुस्र इति आदेशः भवति। कदा निमित्तं किम् अस्ति कथयति? विभक्तौ इति मूले उक्तं खलु। मूले सूत्रार्थं पश्यन्तु। स्त्रीलिङ्गयोः एतौ, नाम स्त्रीलिङ्गे विद्यमानः यदि त्रिशब्दः, सः पुल्लिङ्गे अपि भवति, नपुंसकलिङ्गे अपि भवति, परन्तु स्त्रीलिङ्गे विद्यमानस्य त्रिशब्दस्य विषये एषा चर्चा क्रियमाणा वर्तते। एवं खलु कथयति? स्त्रीलिङ्गयोः एतौ आदेशौ स्तः विभक्तौ परतः। यदा विभक्तिः काचित् परतः भवति तदा। समीचीनम्। ततः तत्र कथयति, अग्रे कथयति, अष्टन आविभक्तौ इत्यतः तदनुवृत्तेरिति भावः। अष्टन आविभक्तौ इत्यनेन इत्यस्मात् सूत्रात् तत्र विभक्तौ इति पदम् अनुवर्तते अतः। समीचीनम्। अग्रे कथयति, जश्यसोः तिसृ अस् इति स्थिते, तर्हि प्रथमाविभक्तिं स्वीकुर्मः, द्वितीयां च विभक्तिं स्वीकुर्मः, युगपत् रूपद्वयस्य सिद्धिं कुर्मः। यतः उभयत्रापि, नाम प्रथमाविभक्तौ तत्र द्वितीयायां विभक्तौ च रूपे भेदः नास्ति। तिस्रः तिस्रः इति रूपद्वयमेव तत्र भवति। समीचीनं। तर्हि तत्र वयम् इदमपि जानीमः यत् त्रि इति शब्दः नित्यबहुवचनान्तः भवति, तस्य एकवचनत्वं द्विवचनत्वं वा न भवति। समासे कदाचित् भवति। समासविषयः तु अस्माभिः अग्रे पठिष्यते। नाम समासे यदि पतितः त्रिशब्दः, तर्हि कथं तत्र रूपाणां व्यवस्था भवति इति तु वयम् अचिरेण द्रक्ष्यामः। समीचीनम्। एवं तर्हि प्रकृते त्रि इत्यस्मात् शब्दात् जस् प्रत्ययः परतः भवति, तस्य अस् अवशिष्यते। त्रिशब्दाच्च परतः शस् इति प्रत्ययः भवति, तस्यापि अस् अवशिष्यते। उभयत्रापि त्रि अस् इत्येव स्थितिः वर्तते। समीचीनं। कथयति तदेव, नाम तत्र त्रि इत्यस्य शब्दस्य स्थाने त्रिचतुरोः स्त्रियां तिसृ चतुस्र इत्यनेन सूत्रेण तिसृ इति आदेशः क्रियते। चतुर्शब्दस्य विषये पश्चात् द्रक्ष्यामः। चतुर् इति शब्दस्य विषये पश्चात् द्रक्ष्यामः। आदौ तिसृशब्दमादाय एव अत्र विमर्शः अस्ति क्रियमाणः। समीचीनं। तर्हि किं कथयति? जश्यसोः तिसृ अस् इति स्थिते, नाम त्रिशब्दस्य स्थाने तिसृ इति ऋकारान्तः आदेशः कृतः इति स्थिते, तत्र अन्यत् कार्यं किमपि कर्तव्यं वर्तते। तदर्थं तत्र साक्षात् अग्रिममेव सूत्रं, त्रिचतुरोः स्त्रियां तिसृ चतुस्र इति अष्टाध्याय्यामपि इतः साक्षात् अग्रिमं यत् सूत्रं भवति, तत् सूत्रम् अपि अत्र पठ्यमानं वर्तते। तच्च सूत्रं भवति एवम्: अचिरऋतः इति। तत्र प्रथमं पदं भवति अचि। अच् इत्यस्य शब्दस्य सप्तमी विभक्तेः एकवचनान्तम् इदं पदं भवति। ततः रः, रः इति, तत्र र इति अस्ति वस्तुतः, तद् प्रथमान्तं भवति। तत्र नाम प्रथमाविभक्तेः एकवचनं तत्र भवति। तत्र शाकल्यलोपवशात् विसर्गश्रवणं न जायमानं वर्तते। समीचीनं। ऋतः, ऋतः इति षष्ठीविभक्तेः एकवचनान्तं रूपं भवति। तत्र ऋत् इति तकारान्तः शब्दः भवति, तस्य षष्ठीविभक्तेः एकवचनमिदं ऋतः इति भवति इति भावः। समीचीनं। ततः तत्र कथयति, चषसोः, नाम तदेव अग्रे पश्यन्तु। सूत्रार्थः व्याख्यात्रा किमुच्यमानं वर्तते? पूर्वसूत्रात् तिसृ चतुस्र इत्यनुवर्तते।
गतसूत्रमेव यद् वर्तते तस्मात् तिसृ इत्यस्य अनुवर्तनं भवति। तच्च इह लुप्तषष्ठीकम् आश्रीयते, नाम षष्ठ्यन्ततया तस्य अत्र आश्रयणं भवति इति भावः। तदाह तिसृ इत्यादिना इति मूलेनोक्तं, परन्तु तिसृ इत्यादिः इत्येवं रीत्या सूत्रार्थः मूले आरब्धः वर्तते। अर्थात् अत्र मम पुस्तके इत्यादिना इत्यपि स्थूलाक्षरैः दृश्यमानं वर्तते, तद् मूले नास्ति। यथा व्याख्याता तावन्तं भागं स्थूलाक्षरेण प्रकटयति, इङ्गितं करोति, यः मूले उक्तः भवति। अस्तु, तर्हि पश्यन्तु तत्र किमुक्तं। मूले पश्यन्तु, तिसृ चतस्रः एतयोः ऋकारस्य, नाम एतयोः यः ऋवर्णः वर्तते तस्य रेफादेशः स्यात्, तस्य स्थाने रेफः भवति, रकारः भवति। रेफः अपि शुद्धः प्रयोगः वर्तते, रकारः अपि शुद्धः प्रयोगः वर्तते, उभयथापि वक्तुं शक्नुमः। रकारादेशः स्यात् अचि, नाम अच यदा परतः भवति तदा। समीचीनं। कथयति अग्रे। आम्, तर्हि एतावता एव किं सिद्धं तत् पश्यामः। तिसृ इत्यत्र यः ऋवर्णः वर्तते तस्य स्थाने रवर्णः आगतः। समीचीनं। सूत्रे र इत्यत्र अकारः उच्चारणार्थकः, वस्तुतः व्यञ्जनभूतः रेफः एव तत्र विवक्षितः इति भावः। समीचीनम्। अतः तत्र तिस् र अस् मेलनेन तिस्रस् उभयत्रापि, नाम प्रथमायां द्वितीयायां चापि तिस्रस् इत्यवस्थायां सस्य ऋत्वविसर्गे सति तिस्रः इति प्रयोगः सिद्धः भवति। समीचीनं। ततः तत्र कथयति, व्याख्याता कथयति, ननु इको यणचि इत्येव सिद्धम्। एवं खलु, किं भोः, अचिररितः इत्यनेन रेफः इति ऋवर्णस्य स्थाने आदेशः उच्यमानः वर्तते, कुतः एतावान् आयासः? इको यणचि इत्यनेन यण एव खलु अयं रेफः अत्र लब्धुं शक्यः इत्यदाह। सत्यं, नाम लब्धुं शक्यः, परन्तु विचिन्त्य एव इदं वचनम् आरब्धं वर्तते। यणः केचन अपवादाः अत्र प्राप्यमाणाः वर्तन्ते, ते अपवादाः अपि अत्र यथा प्रवृत्ताः न स्युः, तेषामपि बाधः स्यात्। तदर्थम् इदं सूत्रम् अतीव विचिन्त्य सूत्रकारेण आरब्धं वर्तते इति भावः। आह, किमाह? कथयति, गुणदीर्घोत्वानामपवाद इति। मूले पश्यन्तु, गुणदीर्घोत्वानामपवादः, गुणश्च दीर्घश्च उत्वञ्च, गुणदीर्घोत्वानि तेषां, गुणदीर्घोत्वानाम् अपवादः। वयं जानीमः, नाम अस्माभिः अत्र कः गुणः प्राप्नोति, केन प्राप्नोति इति अस्माभिः पूर्वं पठितं वर्तते। दीर्घः च केन प्राप्नोति, कीदृशः दीर्घः प्राप्नोति इत्यपि पूर्वं पठितं वर्तते। उत्वञ्च कथं प्राप्नोति, केन प्राप्नोति इत्यपि पूर्वं पठितं वर्तते। तद्व्याख्याता स्मारयन् अस्ति। कथयति, ऋतोङि, सूत्रं तत्र पठितं, ऋतोङि सर्वनामस्थानयोः, सम्यक्, इति गुणस्य, नाम तेन गुणः यदि स्यात् तर्हि ऋस्थाने अर् इति स्यात्। तिसर् अस्, तिसरस्, तत्र तिसरः नाम मातरः पितरः इतिवत् तिसरः इति अनिष्टं रूपं भवति स्म। तन्मा भवतु, तस्य बाधः भवतु, एतदर्थम् इदं सूत्रमत्र आरब्धं वर्तते। एतेन रेफादेशः एव भवतु इत्येतदर्थम्। कथयति, इति गुणस्य। अग्रे किमुक्तं तत्र मूले, दीर्घ इति, दीर्घस्यापि अपवादः भवति। कथयति, प्रथमयोः पूर्वसवर्णदीर्घस्य, एवं खलु, प्रथमयोः पूर्वसवर्णदीर्घः इत्यत्र पूर्वसवर्णदीर्घः यदि स्यात् तर्हि ऋ अ इत्यनयोः द्वयोः स्थाने पूर्वसवर्णदीर्घत्वेन तत्र तिसृस्, तिसृः इति तत्र अनिष्टं रूपं स्यात्, मातृः इतिवत्। समीचीनं। कथयति, पूर्वसवर्णदीर्घस्य अपि अयम् अपवादः भवति, अचिरऋतः। अग्रे कथयति, तत्र मूले किमुक्तम्, उत्वम्, उत्वम् इति तृतीयः विषयः उक्तः खलु, तद्विषये कथयति, ऋतु उत् इति उत्वस्य च रत्वम् अपवादः इत्यर्थः। ऋतु उत् इत्यनेन यदि उत्वं जातं तर्हि द्वयोः स्थाने तत्र उत्वं भवति स्म। द्वयोः स्थाने नाम ऋ अ इत्यनयोः स्थाने उ इति एकादेशः भवति स्म। स च रपरसन् प्रवर्तते स्म। रपरसन् यदा प्रवर्तते स्म तर्हि तत्र तन्नाम
तदेव मातुः पितुः इत्यादिवत् तत्र तिसुः तिसुः इति अनिष्टं रूपं प्रथमा बहुवचने द्वितीया बहुवचने तत्र बहुवचनमेव भवति प्रथमायां द्वितीयायां च अनिष्टानि रूपाणि लभ्यन्ते स्म। तानि मानि अनिष्टानि रूपाणि यथा न लभ्येरन् अत्र आहत्य इको यणचि इत्यनेन यथा रवर्णः प्राप्यते सत्यम् इको यणचि इत्यस्य तु बाधः तत्र दीर्घादिभिः क्रियते, परन्तु अत्र वस्तुतः ऋवर्णस्य स्थाने रवर्णः अपेक्षितः एव। एतदर्थम् इदं सूत्रम् एतान् तत्र एतानि गुणदीर्घोत्वानि अपि प्रबाध्य प्रवर्तेत, तदर्थमिदं सूत्रम् आरब्धं वर्तते इति भावः। कथयति अग्रे तिस्र इति जश्शसोः रूपं जसि शसि च परतः इदं रूपं भवति। जश्शसो रूपम् इत्यत्र मूले व्याख्यातुः पङ्क्तौ जश्शसो इत्यत्र ढ्रलोपे पूर्वस्य दीर्घोणः रोरि रोरि ढ्रलोपे पूर्वस्य दीर्घोणः च इति च प्रवृत्तं वर्तते। नाम षष्ठी अस्ति तत्र जश्शसोः, तर्हि षष्ठी अस्ति तर्हि विसर्गः कुतः न श्रूयेत इति चेत् ढ्रलोपे पूर्वस्य दीर्घोणः आदौ रोरि तदनन्तरं ढ्रलोपे पूर्वस्य दीर्घोणः इत्यनेन दीर्घः अस्ति, अतः तत्र विसर्गश्रवणं न जायमानं वर्तते इति भावः। समीचीनं। कथयति तत्र जसि नाम जसि परतः, जस् यदा परतः भवति तदा ऋतोङि इति गुणस्य रत्वम् अपवादः इति अधुनैव श्रुतम् अस्माभिः पूर्वं, किमपि नास्ति। शसि च प्रथमयोः नाम जसि परतः एव तत्र ऋतोङि सर्वनामस्थाने इति प्रवर्तते, तस्य इदं रत्वम् अपवादः भवति। कथयति शसि प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घस्य रत्वम् अपवादः भवति इति भावः। समीचीनं। तर्हि प्रकृते पश्यन्तु, तिस्रः इति प्रथमा विभक्तिः, तिस्रः इति द्वितीया विभक्तिः। मूले इदं रूपद्वयमपि दत्तं वर्तते। तृतीया विभक्तेः अपि रूपं मूले दत्तं वर्तते तिसृभिः, तत्र किमपि नास्ति। तिसृति प्रातिपदिकं भवति, भिस् इति प्रत्ययः भवति, स्वस्य ऋत्वविसर्गे सति तिसृभिः इति रूपं तत्र सिद्धं भवति। समीचीनं। चतुर्थी विभक्तौ तत्र तिसृभ्यः इति रूपं भवति, पञ्चमी विभक्तौ तिसृभ्यः इति रूपं भवति। सम्यक्। षष्ठ्यां तत्र कञ्चन विशेषं कथयन् अस्ति अग्रे ग्रन्थकारः, व्याख्याता च तत्र इङ्गितं कुर्वन् वर्तते, अतः तद्द्रष्टव्यं। कथयति आमिति, मूले पश्यन्तु, आमि नुमचरत्रिज्वद्भावेभ्यः नुट्पूर्वविप्रतिषेधेन इति पूर्वं पठितं खलु वार्तिकं। तत्र नुटः विषये चर्चा कृता। अधुना अचिर अर्थात् अचिररितः इत्यस्य प्रसङ्गः अधुना समुपस्थितः, अतः तस्य चर्चा अधुना अत्र क्रियते। तत्र अवशिष्टः विचारः अधुना अत्र स्मार्यमाणः वर्तते। पूर्वम् अपि नुटः प्रसङ्गे इदं यदा पठितं वार्तिकं तदापि मया उक्तम् आसीत् यत् नुमः विषये अचिर इति विषये च चर्चा अनुपदमेव अग्रे भविष्यति, अतः अचिर इत्यस्य विषये अत्र चर्चा क्रियमाणा वर्तते। नुमो विषये चर्चा अग्रे अनुपदमेव करिष्यते। समीचीनम्। तर्हि तत्र कथयति आमिति, पङ्क्तिः पठिता। मूले किमुक्तं नुमचरिति नुट्, तत्र पङ्क्तेः स्वारस्यम् आशयं बोधयन् अस्ति व्याख्याता। कथयति तिसृ आम् इति स्थिते नुटं बाधित्वा, नाम नुट् अत्र बाधितो भवति, नुट् न प्रवर्तते इति भावः, ह्रस्वनद्यापो नुट् इत्यनेन। यथा परशास्त्रम् अत्र नुट् भवति। अचिररितः इति रत्वे, नाम अचिररितः इत्यनेन तत्र रत्वं पूर्वं प्रवर्तते। सम्यक् कथयति पूर्वं प्रवर्तते इति कथयति रत्वे तिस्राम् इति प्राप्ते, प्रकृते तिस्राम् इति रूपं स्यात्। नैव, नुट् अत्र अपेक्षितमेव, मया विपरीतम् उक्तं, क्षन्तव्यः। पुनः पश्यन्तु किमुक्तं, तिसृ आम् इति स्थिते नुटं बाधित्वा, यतः नुट् यः वर्तते सः तत्र परशास्त्रत्वं न भजते खलु। नुट् इत्यस्य तु तत्र पूर्वशास्त्रत्वमेव वर्तते, एवं किल। तत्र वयं
उभयोः अपि अनयोः सूत्रयोः तत्र स्थितिं पश्यामः चेत् सप्तमाध्यायस्य प्रथमपादे चतुष्पञ्चाशं सूत्रं भवति ह्रस्वनद्यापनोट्। अपि च अचिरऋतः इति सूत्रं भवति द्वितीयपादे शततमं सूत्रम् इदं च वर्तते। तर्हि अचिरऋतः इति परतः शास्त्रं वर्तते। अतः कथयति किं तिसृ आम् इति स्थिते नुटं बाधित्वा नाम नुटः बाधं कृत्वा परत्वात् अचिरऋतः परत्वात् इति तत्र न उक्तं, मया स्पष्टतया उच्यमानं वर्तते, स्पष्टतार्थम् उच्यमानं वर्तते। कथयति अचिरऋतः इति रत्वे तिस्राम् इति प्राप्ते नाम तिस्राम् इति प्रयोगः तत्र सम्प्राप्तः भवति। समीचीनं। कथयति नुमचिरतृजवद्भावगुणेभ्यः नुट् पूर्वविप्रतिषेधेन नाम अत्र नुट् पूर्वविप्रतिषेधेन प्रवर्तते। नाम तत्र विप्रतिषेधे परं कार्यम् इत्यत्र परम् इति शब्दः इष्टवाचकं भवति। अतः तस्य इष्टवाचकत्वात् अत्र नुट् यः वर्तते सः पूर्वशास्त्रत्वं तस्य वर्तते। अतः पूर्वत्वेन विद्यमानस्यापि तस्य बलीयस्त्वम् अत्र भवति पूर्वविप्रतिषेधम् आश्रित्य। कथयति इति रत्वं बाधित्वा नाम रत्वम् अत्र न भवति, नुडित्यर्थः, नुडेव अत्र भवति इति भावः। कथयति तिसृणां, तर्हि नुटि सति का स्थितिः जाता, तिसृणाम् इति स्थिते नामि इति दीर्घे प्राप्ते नाम तिसृणाम् इत्यस्याम् अवस्थायां पुनः अत्र नामि इत्यनेन सूत्रेण अत्र दीर्घः सम्प्राप्तः भवति। परन्तु नामि इत्यनेन अत्र दीर्घः अपि नापेक्षितः। अतः तिसृणाम् इत्यवस्थायाम् अत्र विशिष्टा काचित् व्यवस्था वक्तव्या वर्तते। तदर्थम् अत्र सूत्रान्तरम् आरभ्यते। इति प्राप्ते सूत्रमत्र आरभ्यते। मूले पश्यन्तु न तिसृ चतुसृ इति षष्ठाध्यायस्य चतुर्थपादस्य चतुर्थम् एव सूत्रं वर्तते। वयं पश्यन्तः स्मः। तत्र सूत्रे द्वे पदे स्तः न इति एकं पदं भवति, तदिदं पदं च प्रथमाविभक्तेः एकवचनान्तं क्षन्तव्यः अव्ययपदं भवति। तिसृ चतुसृ इति तु तत्र षष्ठ्यन्तं पदं भवति, परन्तु अत्र षष्ठ्याः लुक् जातः वर्तते, षष्ठी अत्र न श्रूयते। समीचीनं। ततः नामि इत्यस्मात् सूत्रात् तत् सूत्रमत्र अनुवर्तते। किञ्च ढ्रलोपे पूर्वस्य दीर्घगुणः इत्यतः दीर्घः इति च सूत्रमत्र अनुवर्तते। समीचीनं। तदेव व्याख्याता कथयन् अस्ति। तिसृ चतुसृति लुप्तषष्ठीकं पदम् अग्रे कथयति ढ्रलोपे पूर्वस्य दीर्घोणः इत्यतः दीर्घः इत्यनुवर्तते। तस्मात् दीर्घः इत्यस्य पदस्य अनुवर्तनं भवति इत्यर्थः। समीचीनम्। अग्रे कथयति नामि इति सूत्रं चानुवर्तते नाम अत्र नामि इत्यस्य सूत्रस्य अनुवर्तनं भवति इत्युक्तमेव। अग्रे कथयति तदाह तिसृ इत्यादिनः। मूले पश्यन्तु, सूत्रार्थं पश्यन्तु। तिसृ चतस्रृ एतयोः नामि दीर्घो न स्यात् नाम एताभ्यां परतः यदि नाम् इति भवति नुट् सहिता आम् इति भवति इत्यर्थः, तदा अनयोः दीर्घः न भवति इत्यर्थः। समीचीनम्। अतः तिसृणाम् इत्येव प्रयोगः भवति, तिसॄणाम् इति तु प्रयोगः न भवति इति स्मर्तव्यम्। तिसॄणाम् इत्यपि न सिद्धम् एतावता। कथयति ऋवर्णान्न स्यणत्वं वाच्यम्। समीचीनम्। ऋवर्णान्न स्यणत्वं वाच्यम् इत्यनेन वार्तिकेन प्रकृते ऋवर्णात् परतः विद्यमानस्य नकारस्य णत्वं भवति। अतः तिसॄणाम् इति रूपं तत्र सिद्धं भवति। समीचीनम्। एवञ्च यद्यपि तत्र चतुर् इत्यस्मिन् शब्दे अपि तत्र एतादृशी स्थितिः अस्माभिः तत्र षष्ठी बहुवचने अवलोकयिष्यते, परन्तु सः शब्दः तत्र इकारान्तेषु नान्तर्भवति। तत्र तु शब्दः रेफान्तः वर्तते, चतुर् इति शब्दः। अतः तस्य विवेचनं तु तत्र अजन्त नैव हलन्तस्त्रीलिङ्गप्रकरणे यथाक्रमम् एव करिष्यते। समीचीनम्। अस्तु, अत्र सन्ति अन्येपि केचन विचाराः। तांश्च विचारान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतन पाठस्य तावत् अस्माभिः अत्रैव उपसंहरणं क्रियते। अत्र एतत् सम्बद्धाः विचाराः, त्रिशब्दसम्बद्धाः विचाराः महन्तः च
तत्र अन्येपि अवान्तरविचाराः किञ्च महान् कश्चन शास्त्रार्थः अथवा शास्त्रीयाः विचाराः अग्रे इतोपि सन्ति, तान् अग्रिमपाठे वयं पठिष्यामः। अद्यतनपाठस्य तावत् अत्रैव उपसंहरणं कुर्मः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च अजन्तस्त्रीलिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 9मः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।